श्रीचन्द्राष्टोत्तरशतनाम स्तोत्रम् अथ वक्ष्ये शशिस्तोत्रम् तच्छृणुष्व मुदान्वितः। चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्यापाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रम् तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा
कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्यापाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः
शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लौः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाला भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत्
पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह
क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विज नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्यापाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करे द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा
चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाला भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्यापाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करी द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाला भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च
मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा अथ वक्ष्ये शशिस्तोत्रं तच्छृणुष्व मुदान्वितः चन्द्रो मृतमयः श्वेतो विधुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करे द्विजराजः शशधरः शशि शिवशिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षणः रात्रिनाथो ध्वान्तहर्ता निर्मलो लोकलोचनः चक्षुराह्लादजनकस्तारापतिरखण्डितः षोडशात्मा कलानाथो मदनः कामवल्लभः हंसः स्वामी क्षीणवृद्धो गौरः सततसुन्दरः मनोहरो देवभोग्यो ब्रह्मकर्मविवर्धनः वेदप्रियो वेदकर्मा कर्ता हर्ता हरो हरिः ऊर्ध्ववासी निशानाथः शृङ्गारभावकर्षणः मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधिः ओषधीपतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लौः पुण्यनामा चित्रकर्मासुरार्चितः रोहिणीशो बुधपिता आत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजा धनप्रदः सौन्दर्यदायको दाता राहुग्रासपराङ्मुखः शरण्यः पार्वतीभाल भूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रीतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारिः पापमोचनः इन्दुः कलङ्कनाशी च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियपरः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दर्शो ज्योतिः शास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागी वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारी गौरभानुरिति द्विजा नाम्नामष्टोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रादयो पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यास्य प्रसादेन त्रिसन्ध्या पाठितस्य च सदा प्रसादास्तिष्ठन्ते ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्राद्धमनन्तं च
कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्याः पठेयुस्तु स्त्रीशूद्राः शृणुयुस्तथा श्रीबृहद्धर्मपुराणान्तर्गतं श्रीचन्द्राष्टोत्तरशतनामस्तोत्रम् श्रीचन्द्रार्पणमस्तु। ॐ श्रीचन्द्रदेवाय नमः।